ॐ शुक्लां ब्रह्मविचारसारपरममाद्यं जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाढ्यान्धकारापहम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। मैं कमलेश झा, सहायक प्रोफेसर जुथालाल संस्कृत महाविद्यालय मझौलिया, पश्चिम चंपारण। मैं आज उपशास्त्री के छात्रों के लिए जिनका विषय व्याकरण है उनके लिए सिद्धांत कौमुदी का अजंत पुल्लिंग प्रकरण के अंतर्गत राम शब्द का रूप का ससूत्र निर्देश पूर्वक साधने का, जैसे कि परीक्षा में लिखा जाता है, बतला रहा हूँ। उसमें रामेभ्य तक पढ़ा चुका हूँ, लेकिन पुनः रामेभ्य से आज के पाठ में पढ़ाने जा रहा हूँ। राम शब्द समाप्त होने के बाद मुख्य जो शब्द होंगे, शब्द रूप, उनका जो मुख्य है, जहाँ सूत्र से परिवर्तन होता है, उस शब्द सब बतलाऊंगा। रामेभ्य, रामाय रामाभ्याम रामेभ्य। राम शब्दात चतुर्थी बहुवचन विवक्षायाम भ्यस प्रत्यय विहिते राम भ्यस इति जाते तत्र ययादित्वात् सुप्त्वाच्च सुपिच इत्यनेन दीर्घे प्राप्ते तम बाधित्वा बहुवचने झल्लेत इत्यनेन एकारे विहिते अलुवन्त्यस्य इत्यनेन अन्त्यस्य मकारोत्तरवर्तिनो अकारस्य इत्वे सस्य ऋत्वे विसर्गे अनुबन्धलोपे रेफस्य विसर्गे च कृते रामेभ्यः इति सिद्धम्। उसके बाद है रामात्। राम शब्दात् पंचमी एक वचन विवक्षायाम, राम शब्दात् पंचमी एक वचन विवक्षायाम ङस् समागते राम ङस् इत्यत्र टा ङस् ङसामिनात्स्याः इति सूत्रेण ङसे रदादेशे कृते अकस्सवर्णे दीर्घः इत्यनेन दीर्घे झलां जसो अन्ते इति सूत्रेण दस्य दत्वे वावसाने इति सूत्रेण दस्य विकल्पेन तत्वे चत्वे रामात् इति पक्षे रामात् इति। पुनः सुन लिया जाए। राम शब्दात् पंचमी एक वचन विवक्षायाम ङस् प्रत्यय समागते राम ङस् इत्यत्र टा ङस् ङसामिनात्स्याः इति ङसेरादेशे कृते अकस्सवर्णे दीर्घः इति दीर्घे झलां जसो अन्ते इति अनेन सूत्रेण दस्य दत्वे पावसाने इति सूत्रेण दस्य विकल्पेन तत्वे चर्त्वे रामात् इति पक्षे रामात् इति। अब अगला है रामस्य, षष्ठी एक वचन में। राम शब्दात् षष्ठी एक वचन विवक्षायाम ङसि राम ङस् अत्र टा ङसि ङसामिनात्स्याः इति ङसे स्यादेशे रामस्य इति रूपम्। राम शब्दात् षष्ठी एक वचन विवक्षायाम ङसि राम ङस् अत्र टा ङसि ङसामिनात्स्याः इति ङस् स्यादेशे रामस्य इति रूपम्। रामयोः। राम शब्दात् षष्ठी द्विवचन विवक्षायाम
राम शब्दात् षष्ठी द्विवचन विवक्षायाम् ओस् राम ओस् अत्र ओसि च इत्यनेन ओसि च इति अनेन सूत्रेण अदन्ताङ्गस्य कार्ये प्राप्ते अलोऽन्त्यस्य इति सूत्रेण अकारस्य इत्यनेन आकारस्य जाते रामे ओस् अत्र एचु आयवायावः इति अनेन अयादेशे संयुक्ते भूते रामयोस् इति तत्र सस्य ऋत्वे विसर्गे च रामयोः इति। इसको पुनः सुन लिया जाए। राम शब्दात् षष्ठी द्विवचन विवक्षायाम ओस् राम ओस् अत्र ओसि च इत्यनेन अदन्ताङ्गस्य कार्ये प्राप्ते अलोऽन्त्यस्य इति अनेन सूत्रेण आकारस्य जाते रामे ओस् अत्र एचो अयवायावः इत्यनेन अयादेशे संयुक्ते भूते रामयोस् इति तत्र सस्य ऋत्वे विसर्गे च रामयोः इति रूपम सिद्धम। अब रामयो रामाणाम है अगला प्रयोग। राम शब्दात् षष्ठी बहुवचन विवक्षायाम आम प्रत्यय राम आम अत्र ह्रस्वरद्यापो नुट इति सूत्रेण नुटि तित्वाद आद्यावयवे उकार टकारयोः ऋत्संज्ञायां लोपे च राम नाम इति जाते नाम इति सूत्रेण दीर्घे अट्कुप्वाङ्निं व्यवायेपि इति णत्वे रामानाम इति रामेषु राम शब्दात् सुपि राम सुपीति अत्र तत्र पकारस्य हलन्त्यम् इति संज्ञायां तस्य लोपः इति लोपे बहुवचने झल्लयेत् इति ऐकारे रामेषु इति जाते तत्र आदेशः प्रत्ययो इति स्वस्य खत्वे बीते रामेषु इति रूपं सिद्धं भवति। इस प्रकार राम शब्द रूप का साधनिका दशा समाप्त होता है। अब आपको सर्वे सर्व शब्द का बहुवचन में सर्व राम शब्द सर्व शब्द का प्रथमा बहुवचन में सर्वे होता है। सर्व सर्वौ सर्वे, तो सर्वे आपको उसका साधनिका दशा बतला रहा हूँ। सर्व शब्दात् प्रथमा बहुवचन विवक्षायां जसि समागते जस प्रत्यय सर्वादीनि सर्वनामानि इति सर्वशब्दस्य सर्वनाम संज्ञायां जससि इति जसस्थाने अनेकालसित सर्वस्य इत्यनेन अनेकालत्वात् सर्वादेशे सर्वसि इति जाते लसक्व तद्धिते इति संज्ञायां लोपे च आद्गुणः इति गुणे सर्वे इति रूपं सिद्धम्। एवं क्रमेण सर्वस्मै सर्व शब्दात् चतुर्थ्यैक वचन विवक्षायां सर्वस्मै ये शब्द है उसका साधनिका दशा
सर्व शब्दात् चतुर्थ्येक वचन विवक्षायां ङे प्रत्यये ङे समागते सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनाम संज्ञायां ङेर्जः इति यादेशे प्राप्ते तं बाधित्वा सर्वनाम्नस्मै इत्यनेन ङे इत्यस्य स्थाने अस्मै आदेशे सर्वस्मै इति रूपम्। सर्वशब्दात् चतुर्थीक वचन विवक्षायां ङे प्रत्यये समागते सर्वादीनि सर्वनामानि इति सूत्रेण सर्वनाम संज्ञायां ङेर्जः इति सूत्रेण यादेशे प्राप्ते तं बाधित्वा सर्वनाम्नस्मै इति अनेन सूत्रेण ङे इत्यस्य स्थाने यस्मै आदेशे सर्वस्मै इति रूपं सिद्धं भवति। अब है सर्वस्मात्। सर्व शब्दात् पंचम्येक वचन विवक्षायां सर्व शब्दात् पंचम्येक वचन विवक्षायां असौ विहिते सर्व ङसि अत्र ङसि ङयोः अस्मात् अस्मिनो इति ङसे स्थाने अस्मात् आदेशे कृते सर्वस्मात् इति रूपं सिद्धं भवति। अब सर्वेषां सर्व शब्दात् षष्ठी बहुवचन विवक्षायां सर्व शब्दात् षष्ठी बहुवचन विवक्षायां आमि प्रत्यये सर्व आम इति स्थिते आमि सर्वनामन सुट् इति सुटि उटो लोपे टित्वाद् आद्यावयवे सर्व स आम इति जाते बहुवचने झल्लेत इत्यनेन बकारोत्तरवर्तिनो अकारस्येत्वे आदेशः प्रत्ययो इति सत्वे सर्वेषाम् इति रूपं सिद्धं भवति। इसको पुनः सुन लिया जाए। सर्व शब्दात् षष्ठी बहुवचन विवक्षायां आमि प्रत्यये सर्व आम इति स्थिते आमि सर्वनामन सुट् इति सुटि उटो लोपे टित्वादाद्यावयवे सर्व स आम इति जाते बहुवचने झल्लेत इत्यनेन बकारोत्तरवर्तिनो अकारस्येत्वे आदेशः प्रत्ययो इति खत्वे सर्वेषाम् इति रूपं सिद्धं भवति। अब है सर्वस्मिन्। सर्व शब्दात् सप्तम्येक वचन विवक्षायां ङौषति तस्य स्थाने ङसि ङयोः अस्मात् अस्मिनो इति सूत्रेण अस्मिनादेशे कृते सर्वस्मिन् इति रूपम्। अब पूर्वे पूर्वा। पूर्व शब्दात् प्रथमा बहुवचने झसि समागते सर्वादीनि सर्वनामानि इति सर्वनाम संज्ञा नित्या प्राप्ता तं प्रवाद्य पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायाम् इति सूत्रेण झसि विकल्पेन तां विधाय झससि इति झसस्थाने स्यादेशे सस्येति संज्ञायां लोपे च पूर्व इति जाते आद्गुणः इति अनेन सूत्रेण पूर्वपरयोः स्थाने गुणे कृते पूर्वे इति रूपं सिद्धं भवति। पूर्वो पूर्वे। पूर्व शब्दात् प्रथमा बहुवचने झसि समागते सर्वादीनि सर्वनामानि इति सर्वनाम संज्ञा नित्या प्राप्ता तां प्रवाद्य पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायाम् इति सूत्रेण झसि विकल्पेन तां विधाय झससि
इति जसस्थाने स्यादेशे सचेत संज्ञायां लोपे च पूर्व इति जाते आद्गुणः इत्यनेन पूर्वपरयोः स्थाने गुणे कृते पूर्वे इति रूपम्। अंतरे अंतरावेति अंतर शब्दात जसि प्रत्यय अनंतरम बहिर्योगोपसंज्ञानयोः इत्यनेन सर्वनाम संज्ञायां जससि इति जसस्थाने स्यादेशे लसक्व तद्धिते इति संज्ञायां लोपे च अंतर इति स्थिते आद्गुणः इति गुणे अंतरे इति। इसको पुनः सुन लीजिए। अंतर शब्दात् जसि अनंतरम बहिर्योगोपसंज्ञानयोः इत्यनेन सर्वनाम संज्ञायां जससि इति जसस्थाने स्यादेशे लसक्व तद्धिते इति संज्ञायां लोपे च अंतर इति जाते इति अंतर इति स्थिते आद्गुणः इति गुणे अंतरे इति। पूर्वस्मात् पूर्व शब्दात् पंचमी एक वचन विवक्षायां ngसौ प्रत्यय ngस प्रत्यय पूर्वादिभ्यो नवभ्यो वा इति वैकल्पिके ngस्थाने अस्माद् इत्यादेशे पूर्वस्मात् इति पक्षे पूर्वादिति। पूर्वस्मिन् पूर्व शब्दात् सप्तम्येक वचन विवक्षायां ngौ समागते या ngौ प्रत्यय तस्य स्थाने पूर्वादिभ्यो नवभ्यो वा इत्यस्मिन् आदेशे कृते पूर्वस्मिन् इति पक्षे पूर्वे इति। नेमे नेम शब्दात् जसि प्रत्यय सर्वादीनि सर्वनामानि इति प्राप्तां सर्वस्नाम संज्ञां विकल्पेन प्रवाद्य प्रथम चरम तयालपार्थ कतिपय नियमाश्च इति विकल्पेन जातायां तस्यां जससि इति स्यादेशे अनुबंध लोपे गुणे च नेमे इति। नेम शब्दात् सर्वादीनि सर्वनामानि इति प्राप्तां सर्वनाम संज्ञां विकल्पेन प्रवाद्य प्रथम चरम तयालपार्थ कतिपय नियमाश्च इति विकल्पेन जातायां तस्यां जससि इति स्यादेशे अनुबंध लोपे गुणे च कृते नेमे इति पक्षे नियमाः इति रूपं सिद्धं भवति। अब है निर्जरसो निर्जर शब्दात् प्रथमा द्विवचने औसमागते। निर्जर शब्दात् निर्जरसो शब्द है उसका निर्जर शब्दात् प्रथमा द्विवचने औसमागते। जराया जरसन्यतरस्याम् इति सूत्रेण जरसादेशे प्राप्ते सूत्रे जरा शब्दस्य जरसादेशः प्रोक्तो न तु निर्जर शब्दस्य इति कथम अत्र जरसादेश इति संख्यायां पदांगाधिकारे तस्य च तदन्तस्य इति अंगाधिकारात् तदन्तस्यापि तस्यादिति तदन्तस्यापि स्यादिति प्राप्ते निर्दिश्यमानस्यादेशा भवन्ति इति अनया परिभाषया जरा शब्दस्य जरसादेशः स्यात् इति कथमत्र
जर शब्दस्य जरस इति शङ्कायाम् एकदेश विकृत मनन्यवत् इति जरसादेशे परेणाचा युक्ते परेण अचो युक्ते निर्जरसो इति अब है विश्वपा। उसका विश्वम पाति रक्षति इति अर्थे आतो अनुपसर्गे कह इति प्राप्ते वा स्वरूप न्यायेन अतो मानिन क्वनि वनिफश्च इत्यकारात् बीच प्रत्यय सर्वापहारे कृदन्तत्वात् प्रातिपदिक संज्ञायां प्रथमैक वचन विवक्षायां सुप्रत्यये अनुबंध लोपे सस्युखोरो इति रुत्वे उकारस्य संज्ञायां खर्वसानयोर् विसर्जनीयः इति कृते विश्वपाः इति रूपम्। पुनः सुन लिया जाए विश्वम पाति, इसका व्युत्पत्ति हुआ विश्वम पाति रक्षति इति अर्थे आतो अनुपसर्गे कह इति प्राप्ते बास रूपस्त्र्याम इति न्याये न आतो मनिन क्वनि बनिफश्च आतो मानिन क्वनि बनिफश्च इति चकारात् बीच प्रत्यय तस्य सर्वापहारे कृदन्तत्वात् प्रातिपदिक संज्ञायां प्रथमैकवचन विवक्षायां सुप्रत्यये अनुबंध लोपे सस्युखोरो इति रुत्ये उकारस्य संज्ञायां खर्वसानयोर् विसर्जनीयः इति विसर्गे च कृते विश्वपाः इति रूपं सिद्धं भवति। विश्वपा, विश्वपे, विश्वपाः। तो अब बहुवचन में होता है विश्वपाः। तब वो समझिए विश्वपा शब्दात जसि प्रत्यये चूटु इति जसो जकारस्य संज्ञायां तस्य लोप इति लोपे च विश्वपा अस इति दशायां प्रथमयो पूर्व सवर्णः इति पूर्व सवर्ण दीर्घादेशे प्राप्ते दीर्घा जसि च इति सूत्रेण पूर्व सवर्ण दीर्घ निषेधे जाते अकसवर्णे दीर्घः इति पूर्व पर्यो स्थाने दीर्घादेशे सति सस्य ऋत्वे रस्य विसर्गे च कृते विश्वपाः इति रूपं सिद्धं भवति। विश्वपम, विश्वपे, विश्वपः। द्वितीया में तो विश्वपा शब्दात ससी सुओजस अम औट सस। विश्वपा शब्दात ससी, विश्वपा शब्दात द्वितीया बहुवचन विवक्षायां ससी प्रत्यय लसक्व तद्धिते इति ससः सकारस्य संज्ञायां तस्य लोपः इति लोपे च कृते विश्वपा अस इति स्थिते अत्र सुवर्णपुंसकस्य इत्यनेन सु औजस् अम औट् इत्येतेषां सर्वनाम स्थान संज्ञा विहितत्वात् ससो न सर्वनाम स्थान संज्ञा तेन स्वादि सुसर्वनाम स्थाने तेन स्वादिषु सर्वनाम स्थाने इति सूत्रेण सर्वनाम स्थान भिन्ना स्वादिषु असादिषु परेषु पूर्वस्य विश्वपा शब्दस्य पदसंज्ञायां प्राप्तायां यचिभम् इति अनेन च सर्वनाम स्थान भिन्नेयादिषु स्वादिषु परेषु वसंज्ञायां प्राप्तायां किमत्र विधेयः इति संज्ञायाम् आकडारादेका संज्ञा इत्यनेन एकैव संज्ञा भवति इति नियमात् परत्वाद् अनवकाशत्वाच्च अत्र भसंगेव जाता तस्यां जातायाम् आतो धातोः इति सूत्रेण पा शब्दस्य लोपे प्राप्ते अलो अन्त्यस्य इत्यनेन पकारोत्तरवर्ती आकारस्य लोपे कृते पकारस्य आकारेण सह संयोगे स इत्यस्य रुत्वे अनुबंध लोपे रेफस्य विसर्गे च विश्वपः इति रूपं सिद्धं भवति। एवं क्रमेण अब
हरि हरि शब्दात् प्रथमैक वचन विवक्षायां सुप्रत्यय उकारस्य संज्ञायां लोपे च हरिष इति जाते सस्य ऋत्वे रेफस्य विसर्गे च हरि इति रूपम्। हरि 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 हरय हरि शब्दात् जसि समागते जसि प्रत्यय अनुबंध लोपे हरि अस इति स्थिते पूर्व सवर्ण दीर्घे प्राप्ते तम प्रवाद्य जसि च इति गुणे प्राप्ते अलो अन्त्यस्य इति परिभाषया अन्त्यस्य जाते हरे जस इति गुणे इति भूते एचो अयवायव इति अयादेशे सस्य ऋत्वे विसर्गे च कृते हरयः इति रूपम सिद्धम। अब है हरिन हरिम हरि हरिन हरि शब्दात् शशि हरि शब्दात् द्वितीया बहुवचन विवक्षायां शशि प्रत्यये शशस् सकारस्य संज्ञायां लोपे च हरि अस इति स्थिते अत्र प्रथमयो पूर्व सवर्णः इत्यनेन पूर्व सवर्ण दीर्घादेशे कृते तस्मात् छसो न पुंसि इति स इत्यस्य नकारादेशे सति हरिन इति रूपम सिद्धम भवति। अब है हरिण हरि शब्दात् तृतीयैक वचन विवक्षायां टा समागते शेषो घ्यसखि इति अनेन हरि शब्दात् घिसंज्ञायाम् आंगोनास्त्रियम् इति अनेन सूत्रेण घिसंज्ञकात् हरि शब्दात् परस्य आंगः टा इत्यस्य नादेशे कृते हरिणा इति जाते अत्र अट्कुप्वाङ्गुणं व्यवायेऽपि त्रिणत्वे हरिणा इति रूपं सिद्धं भवति। हरये हरि शब्दात् चतुर्थीक वचन विवक्षायां कृते हरि शब्दात् चतुर्थी एक वचन विवक्षायां कृते एक प्रत्यय लसक तद्धिते इति च नश्येत संज्ञायां लोपे च शेषो घ्यसखि इति घी संज्ञकायां घेण गीति इति गुणे एचो अयवायव इति अयादेशे हरये इति रूपं सिद्धं भवति। अब हरि शब्दात् पंचम्येक वचन विवक्षायां नस समागते नकारस्य संज्ञायां च इति संज्ञायां लोपे च हरि अस इति जाते शेषो घ्यसखि इति घी संज्ञायां घेर्ङिति इति गुणे कृते ङसि ङसोश्च इति पूर्वरूपे ऋत्वे विसर्गे च हरि इति। हरिनाम हरि आम इति स्थिते ह्रस्वनद्यापो नुट इति नुटि नाम इति दीर्घादेशे अट्कुप्वाङ्गुणं व्यवायेऽपि इति ऋणत्वे रामाणाम इति हरिनाम इति हरि आम इति स्थिते इसको पुनः सुन लीजिए। हरि आम हरिनाम हरि आम इति स्थिते ह्रस्वनद्यापो नुट इति नुटि नाम इति दीर्घादेशे अट्कुप्वाङ्गुणं व्यवायेऽपि इति ऋणत्वे हरिणाम इति। हरो हरि शब्दात् सप्तम्येक वचन विवक्षायां ङि समागते ङस्येत संज्ञायां लोपे च हरि इति जाते हरि इति स्थिते शेखो घ्यसखि इति घी संज्ञायाम् अच्यघे इत्यनेन ङे इत्यस्य औकारे घी संज्ञकस्य हरि इत्यस्य स्थाने अकारे प्राप्ते अलो अन्त्यस्य इत्यनेन रेफोत्तरवर्तिन इकारस्य स्थाने अकारे च विहिते हर औ इति जाते वृद्धिरेच इति वृद्धो हरौ इति रूपम सिद्धं भवति। इसको पुनः सुन लिया जाए। हरि शब्दात् हरो हरि शब्दात् सप्तम्येक वचन विवक्षायां ङि समागते
नश्येत संज्ञायाम लोपे च हरि इति स्थिते शेखो घेसक ही इति घी संज्ञायाम अच्यघे इत्यनेन ङे इत्यस्य स्थाने औकारे घी संज्ञकस्य हरि इत्यस्य स्थाने अकारे प्राप्ति अलोअन्त्यस्य इत्यनेन रेफोत्तरवर्तिन इकारस्य स्थाने अकारे च विहिते हरौ औ इति जाते वृद्धिरेच इति वृद्धौ हरौ इति रूपम सिद्धम भवति। इस प्रकार से आज के पाठ को यहीं विराम दिया जाता है। नमस्कार।